श्री शिवस्तुतिः कुबेरकृता स्तोत्रम्। कुबेर उवाच नमाम्यहं देवमजं पुराणमुपेन्द्रवेधूमरराजजुष्टम् शशाङ्कसूर्याग्निसमाननेत्रम् वृषेन्द्रचिह्नं विलयादिहेतुम् सर्वेश्वरेकं त्रिदशैकबन्धुं ध्यानाधिगम्यं जगतोऽधिवासम् तं वाङ्मयाधारमनन्तशक्तिं ज्ञानार्णवं स्थैर्यगुणाकरं च पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषम् स्कालऊटं स्फटिकावभासं नमामि शम्भुं भुवनेकनाथम् कपालिनं मालिनमादिदेवं जटाधरं भीमभुजङ्गहारम् प्रशासितारं च सहस्रमूर्तिं सहस्रशीर्षं पुरुषं वरिष्ठम् यमक्षरं निर्गुणमप्रमेयं तं ज्योतिरेकं प्रवदन्ति सन्तः दूरङ्गमं वेदविदां च वन्द्यं सर्वस्य ह्यस्थं परमं पवित्रम् तेजोनिधिं बालमृगाङ्गमौलिं नमामि रद्रं स्फुरदुग्रवक्त्रम् कालेन्धनं कामदमस्तसङ्गं धर्मासनस्थं प्रकृतिद्वयस्थम् अतीन्द्रियं विश्वभुजं जितारिं गुणत्रयातीतमजं निरीहं मनोमयं वेदमयं च हंसं प्रजापतिसं पुरुहूतमिन्द्रम् अनाहतेकध्वनिरूपमाध्यं ध्यायन्ति यं योगविदो यतीन्द्रा संसारपाशच्छिदुरं विमुक्त्यै पुनः पुनस्तं प्रणमामि नित्यम् न यस्य रूपं न बलप्रभावो न च स्वभावः परमस्य पुंसः विज्ञायते विष्णुपितामहेभ्यस्तं वामदेवं प्रणमाम्यचिन्त्यम् शिवं समाराध्य यमोग्रमूर्ति पपुसमुद्रं भगवानगस्त्यः लेभे दिलीपोऽप्यखिलां सचोर्विं तं विश्वयोनिं शरणं प्रपद्ये सम्पूजयन्तो दिविदेशसङ्घा ब्रह्मेन्द्रमुख्या विविधास्य कामान् तं स्तमयेमि नौमिह जपामि सर्वं वन्देऽभिवन्द्यं शरणं
प्रपद्ये स्तुत्वैवमीशं वीरराम यावत् तावत् सहस्रार्कसमान तेजा ददोषु तस्मै वरदोऽन्धकारे वरत्रयं वैष्णवाणाय देवः नमाम्यहं देवमजं पुराणमुपेन्द्रवेधूमरराजजुष्टम् शशाङ्कसूर्याग्निसमाननेत्रं वृषेन्द्रचिह्नं विलयादिहेतुं सर्वेश्वरेकं त्रिदशैकबन्धुं ध्यानाधिगम्यं जगतोऽधिवासम् तं वाङ्मयाधारमनन्तशक्तिं ज्ञानार्णवं स्थैर्यगुणाकरं च पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषम् स्कालऊटं स्फटिकावभासं नमामि शम्भुं भुवनेकनाथम् कपालिनं मालिनमादिदेवं जटाधरं भीमभुजङ्गहारम् प्रशासितारं च सहस्रमूर्तिं सहस्रशीर्षं पुरुषं वरिष्ठम् यमक्षरं निर्गुणमप्रमेयं तं ज्योतिरेकं प्रवदन्ति सन्तः दूरङ्गमं वेदविदां च वन्द्यं सर्वस्य ह्यस्थं परमं पवित्रम् तेजोनिधिं बालमृगाङ्गमौलिं नमामि रद्रं स्फुरदुग्रवक्त्रम् कालेन्धनं कामदमस्तसङ्गं धर्मासनस्थं प्रकृतिद्वयस्थम् अतीन्द्रियं विश्वभुजं जितारिं गुणत्रयातीतमजं निरीहं मनोमयं वेदमयं च हंसं प्रजापतिसं पुरुहूतमिन्द्रम् अनाहतेकध्वनिरूपमाध्यं ध्यायन्ति यं योगविदो यतीन्द्रा संसारपाशच्छिदुरं विमुक्त्यै पुनः पुनस्तं प्रणमामि नित्यम् न यस्य रूपं न बलप्रभावो न च स्वभावः परमस्य पुंसः विज्ञायते विष्णुपितामहेभ्यः तं वामदेवं प्रणमाम्यचिन्त्यम् शिवं समाराध्ययमुग्रमूर्ति पपुसमुद्रं भगवानगस्त्यः लेभे दिलीपोऽप्यखिलां सचोर्विं तं विश्वयोनिं शरणं प्रपद्ये सम्पूजयन्तो दिवि देशसङ्घा
ब्रह्मेन्द्रमुख्या विविधास्य कामान् तं स्तमे नौमि ह जपामि सर्वं वन्दे विवन्ध्यं शरणं प्रपद्ये स्तुत्वैवमीशं वीररामयावत् तावत् सहस्रार्कसमानतेजा ददोषु तस्मै वरदोऽन्धकारे वरत्रयं वैष्णवाणाय देवः नमाम्यहं देवमजं पुराणमुपेन्द्रवेधूमरराजजुष्टम् शशाङ्कसूर्याग्निसमाननेत्रम् वृषेन्द्रचिह्नं विलयादिहेतुम् सर्वेश्वरेकं त्रिदशैकबन्धुं ध्यानाधिगम्यं जगतोऽधिवासम् तं वाङ्मयाधारमनन्तशक्तिं ज्ञानार्णवं स्थैर्यगुणाकरं च पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषम् स्कालऊतं स्फटिकावभासं नमामि शम्भुं भुवनेकनाथम् कपालिनं मालिनमादिदेवं जटाधरं भीमभुजङ्गहारम् प्रशासितारं च सहस्रमूर्तिं सहस्रशीर्षं पुरुषं वरिष्ठम् यमक्षरं निर्गुणमप्रमेयं तं ज्योतिरेकं प्रवदन्ति सन्तः दूरङ्गमं वेदविदां च वन्ध्यं सर्वस्य ह्यस्थं परमं पवित्रम् तेजोनिधिं बालमृगाङ्गमौलिं नमामि रद्रं स्फुरदुग्रवक्त्रम् कालेन्धनं कामदमस्तसङ्गं धर्मासनस्थं प्रकृतिद्वयस्थम् अतीन्द्रियं विश्वभुजं जितारिं गुणत्रयातीतमजं निरीहं मनोमयं वेदमयं च हंसं प्रजापतिसं पुरुहूतमिन्द्रम् अनाहतेकध्वनिरूपमाध्यं ध्यायन्ति यं योगविदो यतीन्द्रा संसारपाशच्छिदुरं विमुक्त्यै पुनः पुनस्तं प्रणमामि नित्यम् न यस्य रूपं न बलप्रभावो न च स्वभावः परमस्य पुंसः विज्ञायते विष्णुपितामहेभ्यस्तं वामदेवं प्रणमाम्यचिन्त्यम् शिवं समाराध्ययमोग्रमूर्ति पपु समुद्रं भगवानगस्त्यः
लेभे दिलीपोऽप्यखिलां सचोर्वीं तं विश्वयोनिं शरणं प्रपद्ये सम्पूजयन्तो दिविदेशसङ्घा ब्रह्मेन्द्रमुख्या विविधास्य कामान् तं स्तमये नौमि ह जपामि सर्वं वन्देऽभिवन्द्यं शरणं प्रपद्ये स्तुत्वैवमीशं वीरराम यावत् तावत् सहस्रार्कसमानतेजा ददोषु तस्मै वरदोऽन्धकारे वरत्रयं वैष्णवाणाय देवः नमाम्यहं देवमजं पुराणामुपेन्द्रवेधूमरराजजुष्टम् शशाङ्कसूर्याग्निसमाननेत्रं वृषेन्द्रचिह्नं विलयादिहेतुं सर्वेश्वरेकं त्रिदशैकबन्धुं ध्यानाधिगम्यं जगतोऽधिवासम् तं वाङ्मयाधारमनन्तशक्तिं ज्ञानार्णवं स्थैर्यगुणाकरं च पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषम् स्कालऊटं स्फटिकावभासं नमामि शम्भुं भुवनेकनाथं कपालिनं मालिनमादिदेवं जटाधरं भीमभुजङ्गहारम् प्रशासितारं च सहस्रमूर्तिं सहस्रशीर्षं पुरुषं वरिष्ठं यमक्षरं निर्गुणमप्रमेयं तं ज्योतिरेकं प्रवदन्ति सन्तः दूरङ्गमं वेदविदां च वन्ध्यं सर्वस्य ह्यस्थं परमं पवित्रं तेजोनिधिं बालमृगाङ्गमौलिं नमामि रद्रं स्फुरदुग्रवक्त्रम् कालेन्धनं कामदमस्तसङ्गं धर्मासनस्थं प्रकृतिद्वयस्थम् अतीन्द्रियं विश्वभुजं जितारिं गुणत्रयातीतमजं निरीहं मनोमयं वेदमयं च हंसं प्रजापतिसं पुरुहूतमिन्द्रम् अनाहतेकध्वनिरूपमाध्यं ध्यायन्ति यं योगविदो यतीन्द्रा संसारपाशच्छिदुरं विमुक्त्यै पुनः पुनस्तं प्रणमामि नित्यम् न यस्य रूपं न बलप्रभावो न च स्वभावः परमस्य पुंसः विज्ञायते विष्णुपितामहेभ्यः
तं वामदेवं प्रणमाम्यचिन्त्यम् शिवं समाराध्ययमुग्रमूर्ति पपु समुद्रं भगवानगस्त्यः लेभे दिलीपोऽप्यखिलां सचोर्विं तं विश्वयोनिं शरणं प्रपद्ये सम्पूजयन्तो दिवि देशसङ्घा ब्रह्मेन्द्रमुख्या विविधास्य कामान् तं स्तमये नौमि जपामि सर्वं वन्दे विवन्ध्यं शरणं प्रपद्ये स्तुत्वैवमीशं वीररामयावत् तावत् सहस्रार्कसमानतेजा ददोषु तस्मै वरदोऽन्धकारे वरत्रयं वैष्णवाणाय देवः नमाम्यहं देवमजं पुराणामुपेन्द्रवेधूमरराजजुष्टम् शशाङ्कसूर्याग्निसमाननेत्रम् वृषेन्द्रचिह्नं विलयादिहेतुम् सर्वेश्वरेकं त्रिदशैकबन्धुं ध्यानाधिगम्यं जगतोऽधिवासम् तं वाङ्मयाधारमनन्तशक्तिं ज्ञानार्णवं स्थैर्यगुणाकरं च पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषम् स्कालऊतं स्फटिकावभासं नमामि शम्भुं भुवनेकनाथम् कपालिनं मालिनमादिदेवं जटाधरं भीमभुजङ्गहारम् प्रशासितारं च सहस्रमूर्तिं सहस्रशीर्षं पुरुषं वरिष्ठम् यमक्षरं निर्गुणमप्रमेयं तं ज्योतिरेकं प्रवदन्ति सन्तः दूरङ्गमं वेदविदां च वन्द्यं सर्वस्य ह्यस्थं परमं पवित्रम् तेजोनिधिं बालमृगाङ्गमौलिं नमामि रद्रं स्फुरदुग्रवक्त्रम् कालेन्धनं कामदमस्तसङ्गं धर्मासनस्थं प्रकृतिद्वयस्थम् अतीन्द्रियं विश्वभुजं जितारिं गुणत्रयातीतमजं निरीहम् मनोमयं वेदमयं च हंसं प्रजापतिसं पुरुहूतमिन्द्रम् अनाहतेकध्वनिरूपमाध्यं ध्यायन्ति यं योगविदो यतीन्द्रा संसारपाशच्छिदुरं विमुक्त्यै पुनः पुनस्तं प्रणमामि नित्यम्
न यस्य रूपं न बलप्रभावो न च स्वभावः परमस्य पुंसः विज्ञायते विष्णुपितामहेभ्यस्तं वामदेवं प्रणमाम्यचिन्त्यम् शिवं समाराध्ययमुग्रमूर्ति पपु समुद्रं भगवान् अगस्त्यः लेभेदिलीपोऽप्यखिलां सचोर्विं तं विश्वयोनिं शरणं प्रपद्ये सम्पूजयन्तो दिवि देशसङ्घा ब्रह्मेन्द्रमुख्या विविधाश्च कामान् तं स्तमये नौमि जपामि सर्वं वन्देभिवन्द्यं शरणं प्रपद्ये स्तुत्वैवमीशं वीररामयावत् तावत् सहस्रार्कसमानतेजा ददोषु तस्मै वरदोऽन्धकारे वरत्रयं वैष्णवाणाय देवः नमाम्यहं देवमजं पुराणामुपेन्द्रवेधूमरराजजुष्टम् शशाङ्कसूर्याग्निसमाननेत्रं वृषेन्द्रचिह्नं विलयादिहेतुं सर्वेश्वरेकं त्रिदशैकबन्धुं ध्यानाधिगम्यं जगतोऽधिवासम् तं वाङ्मयाधारमनन्तशक्तिं ज्ञानार्णवं स्थैर्यगुणाकरं च पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषम् स्कालऊटं स्फटिकावभासं नमामि शम्भुं भुवनेकनाथम् कपालिनं मालिनमादिदेवं जटाधरं भीमभुजङ्गहारम् प्रशासितारं च सहस्रमूर्तिं सहस्रशीर्षं पुरुषं वरिष्ठं यमक्षरं निर्गुणमप्रमेयं तं ज्योतिरेकं प्रवदन्ति सन्तः दूरङ्गमं वेदविदां च वन्द्यं सर्वस्य ह्यस्थं परमं पवित्रं तेजोनिधिं बालमृगाङ्गमौलिं नमामि रद्रं स्फुरदुग्रवक्त्रम् कालेन्धनं कामदमस्तसङ्गं धर्मासनस्थं प्रकृतिद्वयस्थम् अतीन्द्रियं विश्वभुजं जितारिं गुणत्रयातीतमजं निरीहं मनोमयं वेदमयं च हंसं प्रजापतिसं पुरुहूतमिन्द्रम् अनाहतेकध्वनिरूपमाध्यं
ध्यायन्ति यं योगविदो यतीन्द्रा संसारपाशच्छिदुरं विमुक्त्यै पुनः पुनस्तं प्रणमामि नित्यम् न यस्य रूपं न बलप्रभावो न च स्वभावः परमस्य पुंसः विज्ञायते विष्णुपितामहेभ्यस्तं वामदेवं प्रणमाम्यचिन्त्यम् शिवं समाराध्य यमोग्रमूर्ति पपो समुद्रं भगवान् अगस्त्यः लेभे दिलीपोऽप्यखिलां सचोर्विं तं विश्वयोनिं शरणं प्रपद्ये सम्पूजयन्तो दिवि देशसङ्घा ब्रह्मेन्द्रमुख्या विविधास्य कामान् तं स्तमये नौमि जपामि सर्वं वन्दे विवन्ध्यं शरणं प्रपद्ये स्तुत्वैवमीशं वीररामयावत् तावत् सहस्रार्कसमानतेजा ददोषु तस्मै वरदोऽन्धकारे वरत्रयं वैष्णवाणाय देवः नमाम्यहं देवमजं पुराणमुपेन्द्रवेधूमरराजजुष्टम् शशाङ्कसूर्याग्निसमाननेत्रम् वृषेन्द्रचिह्नं विलयादिहेतुम् सर्वेश्वरेकं त्रिदशैकबन्धुं ध्यानाधिगम्यं जगतोऽधिवासम् तं वाङ्मयाधारमनन्तशक्तिं ज्ञानार्णवं स्थैर्यगुणाकरं च पिनाकपाशाङ्कुशशूलहस्तं कपर्दिनं मेघसहस्रघोषम् स्कालऊतं स्फटिकावभासं नमामि शम्भुं भुवनेकनाथम् कपालिनं मालिनमादिदेवं जटाधरं भीमभुजङ्गहारं प्रशासितारं च सहस्रमूर्तिं सहस्रशीर्षं पुरुषं वरिष्ठम् यमक्षरं निर्गुणमप्रमेयं तं ज्योतिरेकं प्रवदन्ति सन्तः दूरङ्गमं वेदविदां च वन्द्यं सर्वस्य ह्यस्थं परमं पवित्रम् तेजोनिधिं बालमृगाङ्गमौलिं नमामि रद्रं स्फुरदुग्रवक्त्रम् कालेन्धनं कामदमस्तसङ्गं धर्मासनस्थं प्रकृतिद्वयस्थम् अतीन्द्रियं विश्वभुजं जितारिं गुणत्रयातीतमजं निरीहं
मनोमयं वेदमयं च हंसं प्रजापतिसं पुरुहूतमिन्द्रम् अनाहतेकध्वनिरूपमाध्यं ध्यायन्ति यं योगविदो यतीन्द्रा संसारपाशच्छिदुरं विमुक्त्यै पुनः पुनस्तं प्रणमामि नित्यम् न यस्य रूपं न बलप्रभावो न च स्वभावः परमस्य पुंसः विज्ञायते विष्णुपितामहेध्ये तं वामदेवं प्रणमाम्यचिन्त्यम् शिवं समाराध्ययमुग्रमूर्ति पपो समुद्रं भगवान् अगस्त्यः लेभे दिलीपोऽप्यखिलां सचोर्विं तं विश्वयोनिं शरणं प्रपद्ये सम्पूजयन्तो दिविदेशसङ्घा ब्रह्मेन्द्रमुख्या विविधाश्च कामान् तं स्तमेमि नौमि जपामि सर्वं वन्देभिवन्द्यं शरणं प्रपद्ये स्तुत्वैवमीशं वीररामयावत् तावत् सहस्रार्कसमानतेजा ददोषु तस्मै वरदोऽन्धकारे वरत्रयं वैष्णवाणाय देवः। श्री सौरपुराणे पञ्चचत्वारिंशोऽध्यायान्तर्गता कुबेरकृताः श्रीशिवस्तुतिः। शिवार्पणमस्तु। ॐ श्री शिवाय नमः।